चाकसीः जामिखुं गिरिसन्तास्ते विवर्चस्तवै शिवाङ्गिरित्रिताङ्कुरुमाहि गुंसीः उरुखं जगता शिवेन वचसा त्वा गिरिसा च वदामसि यथा नः सर्वविजगदयस्मकं सुमना असता अद्य वोचदधिवक्ता प्रथमो देव्यो विकता अहिंस सर्वाञ्जं भयन् सर्वांश्च जातु धान्यो दराजीः परासु वा असौजस्ताम्रो अरुणौ तपब्रुः सुमङ्गलः जेचेन रुद्रा अपितो दिक्षु श्रिताः सहस्रशो वैकाग्रीडयीमहि असोजो वस्रवति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदार्जः दृष्टो मिटयाति नः नमोऽस्तु नीलग्रीवाय सहस्राक्षायमीडुखे अथोजे अस्य सत्वानो हन्तिभ्यो करं नमः प्रमुञ्च धन्वनस्तमुभयोराज्ञोर्जामा जासते हस्त इखवः पराता भगवो वपाभिजं धनुः कपर्दिनो विसल्यो माणवा उता अन्ये सनस्य जा इखव आपुरस्य निखङ्गतिः जाते त्रिमीडुष्टमस्ते बभूवते धनु तयास्मान् विश्वतस्तमयस्मया परिभुजा परिते धन्वनो हेतिरस्मान् प्रीणक्तु विश्वतः अतो जयपुदिस्तवारे अस्मिन्नदेहितं अवदत्य धनुष्टवगुं सहस्राक्षशते कुदे निशीर्षशल्याना मुखा शिवो नः सुमना भव नमस्त आयुधाय नाथताय कृष्णवे उभाभ्यां मुतते नमो भाव्यां तव धन्वने मानो महन्तमुत मानो अर्वतं मान उक्षन्तमुत मानुक्षितं मानो वदिः पितरं मोत मातरं मानः प्रियास्तन्नोर्द्ररीरिखः मानस्तोके तनये मान आयुखि मानो गोकुमानो अस्वे कुरीरिखः मानो वीरान्द्रभामिनो वदीर्य विमन्तः सदमित्वा हवामहे नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सपिञ्जराय त्रिकिमते पतीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बबलुसाय व्याधिने नानां पतये नमो नमो भवसेते जगतां पतये नमो नमो रुद्राय ततायिने क्षेत्राणां पतये नमो नमः सूताय हन्ते वनानां पतये नमो नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमो भुवन्ताय वायुस्कृतयो खदीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नम उचैर्घोषाय क्रन्दयते पतीनां पतये नमो नमः कृष्णाय तय धावते सत्त्वानां पतये नमो नमः समानाय निव्याधिनाव्याधिनीनां पतये नमो नमो निखङ्गिणककुवायस्तेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गिण इपुदिमते तस्कराणां पतये नमो नमः श्रीकायिभ्यो जिगांसुभ्यो मुष्णतां पतये नमो नमो सीमद्भ्यो नक्तञ्चरभ्यो विकृन्तानां पतये नमः नम उष्णीकिणे गिरिचराय कुरुञ्चानां पतये नमो नमः इकुमद्भ्यो धन्वारिव्यस्तवो नमो नम आतन्मानेभ्यः प्रतिददानेभ्यस्तवो नमो नम आयच्छद्भ्यो सद्भ्यस्तवो नमो नमो विसृजद्भ्यो विद्यद्भ्यस्तवो नमो नमः स्वपद्भ्यो जाग्रद्भ्यस्तवो नमो नमः शयानेभ्य आसीनेभ्यस्तवो नमो नमस्तेभ्यो धावद्भ्यस्तवो नमो नमः सभाभ्य सभापतिभ्यस्तवो नमो नमो स्वेभ्यो स्वपतिभ्यस्तवो नमो नमः आभ्याधिनीभ्यो विवेदन्तिभ्यस्तवो नमो नमः उणाभिस्त्रीगुंहतिभ्यस्तवो नमो नमो
गणेभ्यो गणपतिभ्यस्तवो नमो नमो व्रातेभ्यो व्रातपतिभ्यस्तवो नमो नमो घृतेभ्यो घृतपतिभ्यस्तवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यस्तवो नमो नमः सेनाभ्यः सेनानिभ्यस्तवो नमो नमो रथेभ्यो अरथेभ्यस्तवो नमो नमः क्षत्रिभ्यः संहृतिभ्यस्तवो नमो नमो महद्भ्यो अर्वकेभ्यस्तवो नमः नमस्तभ्यो रथधारीभ्यस्तवो नमो नमः कुलानीभ्यः कर्मारीभ्यस्तवो नमो नमो निखातेभ्यः कुञ्जिष्टेभ्यस्तवो नमो नमः स्वनिभ्यो मृगैभ्यस्तवो नमो नमः स्वभ्यः स्वपतिभ्यस्तवो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च सितिकण्ठाय च नमः दिने च विपुकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिष्टाय च नमो वीडुष्टमाय चेकुमते च नमो हर्षाय च वामनाय च नमो प्रियते च वर्गीयसे च नमो वृताय च सवृते च नमो ज्ञाय च प्रथमाय च नमः आसवै चादिराय च नमः सीज्ञाय च सीव्याय च नमः ऊर्म्याय च वसन्याय च नमो नादीयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जगन्याय च बुद्ध्याय च नमः सोभ्याय च प्रतिसर्जाय च नमो जाम्याय च चेम्याय च नमः श्लोक्याय च वसन्याय च नमः ऊर्जाय च कल्याय च नमो वन्याय च कक्षाय च नमः सर्वाय च प्रतिसर्वाय च नमः आसुकेणाय च सुरताय च नमः सूराय च वेदिने च नमो बिल्मिने च कवचिने च नमो वर्मिणे च वरुकिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो कृष्णवे च परमिसाय च नमो निकङ्गिणे चेकुदिमते नम दक्षिणे कवै चायुधिने च नमः स्वायुधाय सुधन्वने च नमः श्रुत्याय च पत्याय च नमो काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैसन्ताय च नमः गोप्याय च वट्याय च नमो भीग्र्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्क्याय च नमो व्याय च रेक्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः संगवै च पशुपतये च नमो उग्राय च भीमाय च नमो ग्रीवदाय च दूरीवदाय च नमो अन्त्रे च अन्यसे च नमो क्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः संभवाय च मयो भवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः पार्जाय च वार्जाय च नमः प्रतरणाय चोदरणाय च नमो तीर्थ्याय च कुल्याय च नमः सत्याय च प्रेण्याय च नमः सिकत्याय च प्रभजाय च नमः किपुंसिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमः हिरण्याय च प्रवध्याय च नमो वर्ज्याय च गोष्ठ्याय च नमः कल्प्याय च गेज्याय च नमो हृदयाय च निवेक्याय च नमः काट्याय च गौरीष्ठ्याय च नमः सुस्क्याय च हरित्याय च नमः पांसव्याय च रस्याय च नमो लोप्याय च लप्याय च नमः ऊर्व्याय च सूर्याय च नमः पर्णाय च पर्णसदाय च नमः उग्रमाणाय च विनते च नमः आकिदते च प्रकिदते च नमः कुकृतिभ्यो धनुष्कृतिभ्यो नमो नमो वाकिकेभ्यो देवानां वेदेभ्यो नमो विचुनकेभ्यो नमो विक्षुणकेभ्यो नमः आनिरतेभ्याद्रापयन्तस्वपते दरिद्रनीललोहित आसां प्रजानामेकां पशूनामाभिर्मारुमोचना किञ्चना ममता रुद्राय तव श्रीकपर्दिने जयद्वीराय प्रवरामहे मतिः यथा समसद्विपदे चतुर्पदे विश्वं पृष्ठं ग्रामे अस्मिन्ननातुरं मा जाते रुद्रशिवा तनुः शिवा विश्वाभीकजी शिवा ऋतसभीकजी तया नो मिडजीवसि परिणो रुद्रसे त्रिविणतु परित्वेकस्य दुर्मतिरघायो अवैस्तरामगोद्व्यस्तनुपाविडोस्तकाय तनयाय विडा विडुष्टम शिवतमो शिवो नः सुमना भवा परमे वीक्षमायुधाय निधाय कृतिवसानम् आचर पिनाकां विप्रदागैः विकिरीन्द्रं विलोहितं नमस्ते अस्तु भगवः चास्ते सहस्रं एतयो न्यमस्मिन् वपन्तु तः सहस्राणि सहस्रसो बाहुस्तय एतयः तासामीशानो भगवः पराचीना मुखाकृति असङ्ख्याता सहस्राणि जे रुद्रादिभूम्यं मातेकां सहस्रयोजने वधन्वानि तन्मसि सन्मान्त्यर्णवे अन्तरिक्षे भवादि तेकां सहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाः सितिकण्ठादिवगुं रुद्रा उपसृताः तेकां सहस्रयोजने वधन्वानि तन्मसि हे भूतानामधिपतयो विसिकासाः कपर्दिनाः तेकां सहस्रयोजने वधन्वानि तन्मसि हे पतां प्रतिरक्षैर्वृदायुर्वृदाः तेकां सहस्रयोजने
वधन्मानि तन्मसि ये तीर्थानि प्रचरन्ति श्रिकास्तानि कङ्गिणः तेखां सहस्रयोजने वधन्मानि तन्मसि ये विविधन्ति पात्रे कुपिबतो जनानां तेखां सहस्रयोजने वधन्मानि तन्मसि जायेतावन्तस भूयां ससति सौरुद्रवितश्री तेखां सहस्रयोजने वधन्मानि तन्मसि नमोऽस्तु रुद्रेभ्यो ये दिव्येकां वर्गमिकवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमोऽस्तु ते नो वन्तु ते नो मिडयन्तु ते जन्मो दशनो द्वैष्टितमेकां जम्बे दद्मः नमोऽस्तु रुद्रेभ्यो ये अन्तरिक्षे ये कामातैकवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमोऽस्तु ते नो वन्तु ते नो मिडयन्तु ते जन्मो दशनो द्वैष्टितमेकां जम्बे दद्मः नमोऽस्तु रुद्रेभ्यो ये पृथिव्याम् एकामन्नमिकवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमोऽस्तु ते नो वन्तु ते नो मिडयन्तु ते जन्मो दशनो द्वैष्टितमेकां जम्बे दद्मः ॐ स्वः ॐ भुव ॐ भू।